देव्य उवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिनं हारिकिरीटजुष्टं चतुर्भुजं पाशवराभयानि शृणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रीयुगलेन युक्तं शताक्षरत्मानमनल्पभूतं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनादकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भे रमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाक्यदा वा नलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौळावलोक्य चन्द्रं सुषुण्डया मुक्तदया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतां तः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तुकामः समहीध्रपुत्र्या निवारितः पादु सदा कजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवां जितेन करेण चोत्तोल्यननर्तरं यं दन्तावलास्यो भयतः सभायात् आगत्य योच्चैर्हरिणाभिपद्मं तदर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु कुञ्जत्प्रभवावलीं वै तं श्रोत्रदालैरपसारयन्तं स्मरेत् गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजन्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भे रमास्यं कुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचं धनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास शटास्य भीतौ स्वार्थं मुतेऽसौ कलभाननोऽस्तु सिञ्जामनागं शिशुभावमाप्तं केनापि सत्कारणतो दरिद्र्यां वक्तारमाद्यं नियमाधिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचामृकाक्ष्या सम्भोगलोलं विदविह्वलाङ्गं विघ्नौकविध्वंसनसक्तमेघं नमामि कान्तं द्विरदाननं तं हेरम्बौद्ध्यद्रविकोटिकान्तः पञ्चाननेनाभिविचुम्बिदास्यः मुनीन् सुरान् भक्तजनां च सर्वान् सपादुरत्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिः तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलता विभास्ये वेलाजले लम्भपतिः प्रभीतः विचिन्त्य कस्येति सुरास्ततादं विश्वेश्वरं वाक्पिरभिष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मदतत्स्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थानोपरं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिवतीव शुद्धः संसेव्यते चेन्दिरया निदां तं दारिद्र्यसङ्गं सविदारयेन्नः इति श्रीरुद्रयामलतन्त्रे हरगौरीसंवादे उच्छिष्टगणेशस्तोत्रं समाप्तम्।